श्रीगोमात्रे नमः। आङ्ग्लेयसंवत्सरप्रकारेण अद्य एप्रिल् मासे सोमवासरे 25 दिनाङ्कः 26तमे 2000 सनातनपञ्चाङ्गप्रकारेण श्री पराभवनामसंवत्सरे उत्तरायणे वसन्तऋतु वैशाखमासे शुक्लपक्षे इन्दुवासरे एकादशी तिथौ पूर्वाफाल्गुनी नक्षत्रे अद्य देवदेवस्य नामस्मरणमुत्तमम्। अधुना अहं तस्य देवस्य प्रीत्यर्थम् एकं श्लोकं पठामि। अद्य विशिष्टतः मोहिनी एकादशी। ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः। सर्वेषामपि शिवानुग्रहप्राप्तिरस्तु, श्रीरस्तु, शुभमस्तु, तदास्तु।